श्रीनीलस्तोत्रम् अथवा श्रीनीलनागराजस्तोत्रम्। अथ श्रीनीलस्तोत्रम्। चन्द्रदेव उवाच। नमस्ते नागराजेन्द्र नीलनीलोत्पलद्युते नीलमेघचय प्रेक्ष नीलतोलकृतालय फणानां त्वं शतैर्नाग शैभसे सप्तभिः सदा सप्तसप्तिरिवार्चिस्मा व्राजसे त्वं गभस्तिभिः। त्वं नीलनीलभाविनितपापैर्देवेश देवैरपि नेक्षसे त्वं नागेन्द्र इवाम्बरस्थो ध्यानेन विद्वद्भिरपीहमानः। त्वं नीलयोगेश इवासनस्थो वेदार्थविद्भिर्विविधैर्विधानैः संसारकार्येषु सूराय कृद्भिराराध्यसे मोक्षफलाय विप्रः। नागेश नीलार्चिरिवामरेशैर्विज्ञायसे सूर्य इवाम्बरस्थः। त्वं नीलनीलार्चिरिवोज्ज्वलश्च सुभक्तकार्याणि विधास्यमानः। दृष्टो मया कारणमेव देव भूमिसकाशात् पतता बलेन स्मृतोर्चितो मोचयमेति दुःखात् त्रायस्व मां भोगिपते नमस्ते। त्वं नीलनीरोघचय प्रकाशो विराजसे विष्णुरिवामरेशः। विधिर्विधाता रमसे फणीश त्वां वासुदेवं प्रणतोमि नित्यं। त्वां नीलनीलाम्बरनीलनत्र माकाशवत्सर्वगतं सुरेशं ध्यायन्नरो योऽप्यजितेन्द्रियो वा नागेन्द्रमुच्येत तव प्रसादात्। नीलत्वामेव वेदार्थे जगुर्वेदाः सनातनं देवं बहुमुमुक्षूणां कामिनां चार्थसाधनं। त्वत्प्रकाशं यतो ब्रह्म निर्मलं निष्फलं परं सूक्ष्मतो व्योमनिर्दिष्टं सर्वगात्रैरकृत्रिमम्। अकिञ्चनो वदान्यस्त्वमतिसूक्ष्मोऽसि च पृथुः। अर्थाश्रयो महार्थस्त्वं स्तव्यस्तस्याक्षरस्य च। कुद्रुः पुत्रसहस्रेण नागराजेन्द्रशोभिता त्वया तु राजतेत्यर्थं विष्णुनैवादितिर्यथा। त्वमेव तपसात्यर्थं तथा विद्योतसे प्रभो तोयं हिमं शिखरांश्च तथा मुञ्चसि धार्मिक। प्रजापतिः कश्यपो हि सर्वभूतपिता प्रभुः त्वया तु शोभतेत्यर्थं पुत्रेणात्यन्तधार्मिकः। त्वयि धर्मश्च सत्यं च क्षमा च सततं प्रभो देवासुरविमर्देषु शतशोथ सहस्रशः। त्वया विनिहता दैत्या देवब्राह्मणकण्टकाः वरदस्त्वं वरेण्यश्च बलारिर्बलहा विभुः। भक्तानुकम्पि भक्तश्च देवदेवे जनार्दने तस्यातिदयितश्चासि यथा नागः स वासुकिः। धनदस्ते सखा नाग यथा शर्वस्य नित्यदा धनदश्चासि भक्तानां धनेश इति विश्रुतः। नागानां त्वं गतिर्नित्यं देवानामिव वासवः। भक्तिमानस्मि ते नित्यं त्वं च जानासि धार्मिक। इति श्रीनीलतपुराणे नीलस्तोत्रम् अथवा चन्द्रकृतं नीलनागराजस्तोत्रं सम्पूर्णम्।